सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। एकादशदशकस्य तृतीयः श्लोकः। भवद्दिदृक्षून् भवनं विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। पदच्छेदः। भवद्दिदृक्षून् भवनं विविक्षून् द्वास्थौ जयः तान् विजयः अपि अरुन्धां तेषां च चित्ते पदम् आप कोपः सर्वं भवत्प्रेरणया एव भूमन्। अन्वयः। भवद्दिदृक्षून् भवनं विविक्षून् तान् द्वास्थौ जयः विजयः अपि अरुन्धाम् तेषां चित्ते कोपः पदम् आप च। हे भूमन् सर्वं भवत्प्रेरणया एव। सनकादयः षट्कक्षाः अतीत्य अधुना सप्तमकक्षायाः प्रवेशनकवाटं प्राप्तवन्तः। तत्र तान् सनकादीन् द्वास्थौ द्वारपालकौ अरुन्धाम् इति अस्मिन् श्लोके। किं विधान् सनकादीन् द्वारपालकौ अरुन्धाम्? भवद्दिदृक्षून् भवनं विविक्षून् भवद्दिदृक्षून् द्रष्टुम् इच्छुः दिदृक्षुः बहुवचने दिदृक्षवः तान्। दृश् धातोः सनन्तात् उप्रत्ययः। भवन्तं द्रष्टुमिच्छून् भवन्तं दिदृक्षून् भवद्दिदृक्षून् भगवन्तं विष्णुं दृष्ट्वा वन्दितुम् इच्छून् समाधिगम्यं भवन्तं नयनगोचरीकर्तुकामान् तान् सनकादीन्। तर्हि किं करणीयम्? अन्तः प्रवेष्टव्यम्। अतः उच्यते भवनं विविक्षून् भगवतः मणिमन्दिरं विविक्षून् वेष्टुम् इच्छून्। विषप्रवेशने इत्यस्मात् सनन्तात् पूर्ववत् उप्रत्ययः। भवनं प्रवेष्टुम् अभिलषतः आरब्धवतः समाधिगम्यं भगवन्तं चक्षुषा साक्षात्कर्तुम् इच्छावतः अत एव सप्तमीं कक्षां प्रवेष्टुम् आरब्धान् तान् सनकादीन् द्वास्थौ अरुन्धाम्। द्वास्थौ द्वारि तिष्ठति इति द्वास्थः द्वार शब्दः। द्वारि स्थितौ प्रवेशनकवाटस्थौ भक्तियोगेन भगवन्तम् आराध्य भगवता सारूप्यं प्राप्य भगवतः निकेतनस्य द्वारपालकतां प्राप्तौ। भगवत्सारूप्यं प्राप्तौ द्वारपालौ कौ? जयः विजयः अपि। तयोः नाम जयः विजयः अपि समुच्चये। जय विजयो अरुन्धां वेत्रेण प्रत्यषेधताम्। रुधिरावरणे इत्यस्मात् लङ्लकारे परस्मैपदे प्रथमपुरुष द्विवचनम्। अरुणत् अरुन्धाम् अरुन्धन्। जय विजयो तान् अरुन्धाम्। तदा तेषां सनकादीनां चित्ते मनसि कोपः क्रोधः पदं स्थानम् अवकाशम् आप च प्राप च। आप्ल व्याप्तौ इत्यस्मात् लिट्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम् आप च। चकारः समुच्चये। भागवते तृतीये स्कन्धे पञ्चदशे अध्याये उच्यते तान् वीक्ष्य वातरशनाश्चतुरः कुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्खलयताम् अतदर्हणांस्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ तौ जय विजयो वातरशनान् वृद्धान् दशार्धवयसः पञ्चवयस्कान् विदितात्मतत्त्वान्
तान् चतुरः कुमारान् सनत्कुमारान् वीक्ष्य तेजः विहस्य परिहासं कृत्वा अतदर्हणान् अनर्हान् तान् वेत्रेण च अस्खलयताम्। भगवद्दर्शनस्य भङ्गः जातः इत्यस्मात् सहसा ईषत् कामानुजेन अर्थात् कोपेन उपप्लुताक्षाः सनकादयः ऊचुः। आचार्याः अग्रे वदन्ति वैकुण्ठनिलयः रजस्तमोविकारवर्जितोऽस्ति। तत्र भगवत्सारूप्यं प्राप्य वर्तमानयोः जयविजययोः कथम् अहङ्कारः समभवत्। भगवतः वैकुण्ठनिलये भगवता साकं परमप्रेमलक्षणया भक्त्या सारूप्यं प्राप्य स्थितयोरपि अहङ्कारादेः उद्भवस्य अयुक्तत्वात् पुनः कथं वा सात्विकानां मुनीश्वराणां सनकादीनां क्रोधश्च समभूत् इत्यतः आह हे भूमन् सर्वं भवत्प्रेरणया एव इति। हे भूमन् कालदेश अपरिच्छिन्न कालतः देशतः वा अपरिच्छिन्न अचिन्त्य वैभव सर्वं सनकादीनां वैकुण्ठप्राप्तिः जयविजययोः तत्प्रतिकूलाचरणं मुनीनां कोपश्च एतत् सर्वं हे भूमन् भवतः वराह नरसिंह श्रीराम कृष्णाद्यवतारैः क्रीडिष्यतः भगवतः भवतः ईश्वरस्य प्रेरणया एव इत्यर्थः। भवत्प्रेरणया भवतः प्रवर्तनया प्रवर्तनेन सनकादीनां भवन्निलयप्राप्तिः तत्र तेषां भवद्वास्थपालकर्तृकरोधश्च इत्येतत् सर्वं भवत्प्रेरणया एव अयं तु कारणान्तरव्यवच्छेदार्थकः। भगवन्तं विष्णुं दृष्ट्वा वन्दितुम् अभिलषतः तथा भगवतो मणिमन्दिरं प्रवेष्टुम् आग्रहवतश्च तान् सनकादीन् जयः विजयश्च इत्येवं भगवतो द्वारपालकौ वेत्रेण प्रत्यषेधताम्। तदा सनकादीनां मनसि क्रोधः समजनि च। हे भूमन् सर्वमेतत् नूनं भवत्प्रेरणया एव भवेत् इति सारः। भवद्दिदृक्षून् भवनं विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः।